तृतीय स्कंदः अथैकविंशोऽध्यायः 21st chapter from sloka 23 श्री भगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितत् यदर्थमात्मनियमैः त्वयैवाहं समर्चितः। न वै जातु वृषैव स्यात् प्रजाध्यक्ष्यमदर्हणम् भवद्विदेष्वतितराम् मयि संगृहीतात्मना प्रजापतिसुतः सम्रान् मनुर्विख्यातमङ्गलः ब्रह्मावर्तं यो दिवसन् शास्ति सप्तार्णवां मही सचेह विप्रराजर्षिः महिष्या शतरूपया आयास्यति दिदृक्षुस्त्वाम् परश्वो धर्मकोविदः आत्मजामसि तापाङ्गी वयश्रीलगुणान्विता मृगयन्ती पतिं दास्यति अनुरूपायते प्रभो समाहितं ते हृदयम् यत्रेमान् परिवत्सरान्
नृपवधूः काममाशु भजिष्यति यात आत्मभृतं वीर्यम् नवधा प्रसविष्यति वीर्ये त्वदीये ऋषय आदास्यन्ति अंजसात्मनः त्वं च सम्यगनुष्ठाय निदेशं म उषत्तमः मयि तीर्थे कृताशेष मयि तीर्थी कृताशेष प्रियार्थो मां प्रपत्स्यसि कृत्वा दयां च जीवेषु दत्त्वा च भयमात्मवान् मयि आत्मानं सह जगत् द्रक्ष्यसि आत्मनि चापि माम् सहायं स्वं शकलया त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्याम् प्रणेष्ये तत्त्वसंहिताम् मैत्रेय उवाच एवं तम् अनुभाष्याथ भगवान् प्रत्यगक्षजः जगाम बिन्दुसरसः सरस्वत्या परिश्रितात्
निरीक्षितस्तस्य ययौ अशेष सिद्धेश्वराभिष्टुत सिद्धमार्गः निरीक्षितस्तस्य ययावशेष सिद्धेश्वरभिष्टुत सिद्धमार्गः आकर्णयन् पत्ररथेन्द्र पक्षैः उच्चारितं स्तोममुदीर्णसाम अथ संप्रस्थिते शुक्ले कर्दमो भगवान् ऋषिः आस्ते स्वबिन्दु सरसे तं कालं प्रतिपालयन् मनुष्यन्दनमास्थाय शातकौम्भ परिच्छदम् आरोप्य स्वां दुहितरम् सभार्यः पर्यटन्महि तस्मिन् सुधन्वन्नहनि भगवान् यत्समादिशत् उपायाद् आश्रमपदम् मुने शान्तव्रतस्य तत् यस्मिन् भगवतो नेत्रात् न्यपतन् अश्रुबिन्दवः कृपया सम्परीतस्य प्रपन्नेऽर्पितया वृषम् तत्त्वै बिन्दुसरो नाम
सरस्वत्या परिप्लुतम् पुण्यं शिवामृतजलम् महर्षिगणसेवितम् पुण्यद्रुमलताजालैः पूजत्पुण्यमृगद्विजैः सर्वर्तुफलपुष्पाढ्यम् वनराजिश्रियान्वितम् मत्तद्विजगणैर्गुष्टम् मत्तभ्रमरविभ्रमम् मत्तबर्हि नटाटोपम् आह्वयन् मत्तकोकिलम् कदम्ब चम्पकाशोक करञ्जबकुलासनैः कुन्दमन्दारकुटजैः चूतपोतैरलङ्कृतम् कारण्डवैप्लवैर्हंसैः पुररैजलकुक्कुटैः तारसैश्चक्रवाकैश्च चकोरैर्वल्गुकूजितम् तथैव हरिणे क्रोडैः श्वाविद्गवय कुञ्जरैः गोपुच्छैर्हरिभिर्मर्कैः नकुलैर्नाभिभिर्वृतम् प्रविश्य तत्तीर्थवरम्
आदिराजः सहात्मजः ददर्श मुनिमासीनम् तस्मिन् हुताशनम् विद्योतमानं वपुषा तपसि उग्रयुजाचिरम् नातिक्षामं भगवतः स्निग्धापाङ्गावलोकनात् तद्वया हृता मृदकला पीयूषश्रवणेन च रांशुं पद्मपलाशाक्षम् जटिलं चीरवाससम् उपसंसृत्य मलिनम् यथार्हणमसंस्कृतम् अतोटचमुपायातम् हृदेवं प्रणतं पुरः सपर्यया पर्यगृह्णात् प्रतिनन्द्यानुरूपया गृहीतार्हणमासीनम् संयतं प्रीणयन् मुनिः स्मरन् भगवदादेशम् इत्याह श्लक्ष्णया गिरा नूनं चङ्क्रमणं देव सतां संरक्षणाय ते वदाय च सतां यस्त्वं हरे शक्तिर्हि पालिनी यो
लोकेन्द्वग्नीन्द्रवायुना यमधर्मः प्रचेतसाम् रूपाणि स्थान आदत्से तस्मै शुक्लाय ते नमः न यदारतमास्थाय चैत्रं मणिगणार्पितम् विस्फूर्जच्छण्डकोदण्डः रथेन त्रासयन्नघान् सैन्यचरणक्षुण्णम् वेपयन्मण्डलं भुवः विकर्षन् बृहतीं सेनाम् पर्यटसि अंशुमानिव तदैव सेतवः सर्वे वर्णाश्रमनिबन्धनाः भगवत् रचिता राजन् भिद्येरन्बत दस्युभिः अधर्मश्च समेधेत लोलुपैर्व्यङ्कुशैर्नृभिः शयाने त्वयि लोकोऽयम् दस्युग्रस्तो विनङ्क्ष्यति अथापि पृच्छे त्वां वीर यदर्थं त्वमिहागतः तद्वयं निर्व्यलीकेन प्रतिपद्यामहे हृदा Yeah.